नमो तस्स भगवतो अरहतो सम्मा सम्बुद्धस्स। नमो तस्स भगवतो अरहतो सम्मा सम्बुद्धस्स। नमो तस्स भगवतो अरहतो सम्मा सम्बुद्धस्स। समन्ताचक्रवालेषु अत्रागच्छन्तु देवता सद्धम्मं मुनिराजस्य शृण्वन्तु सख्खमोक्षदम्। धम्मश्रवणकालो अयं भदन्ता परितधम्मश्रवणकालो अयं भदन्ताति। भवतु सर्वमङ्गलं रक्षन्तु सर्वदेवता सर्वबुद्धानुभावेन सदा सोत्थि भवन्तु ते। भवतु सर्वमङ्गलं रक्षन्तु सर्वदेवता सर्वधर्मानुभावेन सदा सोत्थि भवन्तु ते। भवतु सर्वमङ्गलं रक्षन्तु सर्वदेवता सर्वसङ्घानुभावेन सदा सोत्थि भवन्तु ते। भवतु सर्वमङ्गलं रक्षन्तु सर्वदेवता सर्वबुद्धानुभावेन सर्वधर्मानुभावेन सर्वसङ्घानुभावेन सर्वदुःखविनाशाय सर्वभयविनाशाय सर्वरोगविनाशाय विपत्तिपटिवहाय सर्वसम्पत्तिसिद्धिया सर्वदुःखविनाशाय परितं ब्रूथमङ्गलम्। विपत्तिपटिवहाय सर्वसम्पत्तिसिद्धिया सर्वभयविनाशाय परितं ब्रूथमङ्गलम्। विपत्तिपटिवहाय सर्वसम्पत्तिसिद्धिया सर्वरोगविनाशाय परितं ब्रूथमङ्गलम्। यं दुर्निमित्त अवमङ्गलं च यो चामणापो सकुणससदो पापगहोदस्सुपीनङ्कन्तं बुद्धानुभावेन विनाशमेन्तु। यं दुर्निमित्त अवमङ्गलं च यो चामणापो सकुणससदो पापगहोदस्सुपीनङ्कन्तं धम्मानुभावेन विनाशमेन्तु। यं दुर्निमित्त अवमङ्गलं च यो चामणापो सकुणससदो पापगहोदस्सुपीनङ्कन्तं सङ्घानुभावेन विनाशमेन्तु।
नमो तस्स भगवतो अरहतो सम्मा सम्बुद्धस्स नमो तस्स भगवतो अरहतो सम्मा सम्बुद्धस्स नमो तस्स भगवतो अरहतो सम्मा सम्बुद्धस्स सतत वितत किंति पापधम्म पहीणं तिभवहित विधानं सब्बलोकेककेतुम् अमितमतिमणं धंसतिन्नं मेरुसारं सुगतमहामुदारं रूपसारं नमामि सम्पिन्नं लक्खणं विराजितरूपसारं सारं विचित्तनयधारितं धम्मदेहं देहं च रक्षितं भवत्तयं नय्यलोकं लोकन्युतं जिनवरं शिरसा नमामि दशबलधारिं महाकारुणिकं असाधारणनाणं अनन्तनाणं अरियगुणवन्तं महागुणवन्तं वन्दयामि वन्दनीयं पूज्यनीयाभिपूजनीयं दक्षिणारहं लोकनाथं सभ्यन्युसब्बदस्सावि धम्मराजं धम्मस्सामि अनन्तपुण्यवन्तं समन्तं चक्षुदीपदुत्तमं भगवन्तं सम्मा सम्बुद्धं अनुसरामि सम्मा सम्बुद्धं तं शिरसा नमामि हेतुपच्चयो आरम्मणपच्चयो अधिपतिपच्चयो अनन्तरपच्चयो समनन्तरपच्चयो सहजातपच्चयो अन्यमन्यपच्चयो निसय्यपच्चयो उपनिषय्यपच्चयो पुरेजातपच्चयो पच्छाजातपच्चयो आसेवनपच्चयो कम्मपच्चयो विपाकपच्चयो आहारपच्चयो इन्द्रियपच्चयो नानपच्चयो मग्गपच्चयो संपयुक्तपच्चयो विपयुक्तपच्चयो अत्थिपच्चयो नत्थिपच्चयो विगतपच्चयो अविगतपच्चयोति विचितमतिगम्भीरमणन्त नयमण्डितं पट्ठाणं सम्मसन्तस्स विमलामितबुद्धिया यस्य देहाणि खामिन्सु सुभाच्छप्पनरंसियो नीलपीतारक्तसेता
मज्जेटाच पभंसरा तं लोकनाथं सुगतं धम्मं च जीनसेवितं संगनिरङ्गनं सेठ्ठं नमामि शिरसादरम् सो भगवा इति अरहं वत सो भगवा तं भगवन्तं अरहन्तं शरणं गच्छामि तं भगवन्तं अरहन्तं शिरसा नमामि सो भगवा इति सम्मा सम्बुद्धो वत सो भगवा तं भगवन्तं सम्मा सम्बुद्धं शरणं गच्छामि तं भगवन्तं सम्मा सम्बुद्धं शिरसा नमामि सो भगवा इति विद्याचरणसम्पन्नो वत सो भगवा तं भगवन्तं विद्याचरणसम्पन्नं शरणं गच्छामि तं भगवन्तं विद्याचरणसम्पन्नं शिरसा नमामि सो भगवा इति सुगतो वत सो भगवा तं भगवन्तं सुगतं शरणं गच्छामि तं भगवन्तं सुगतं शिरसा नमामि सो भगवा इति लोकविदुवत सो भगवा तं भगवन्तं लोकविदु शरणं गच्छामि तं भगवन्तं लोकविदु शिरसा नमामि सो भगवा इति अनुत्तरो पुरीसदम्मसारथी वत सो भगवा तं भगवन्तं अनुत्तरं पुरीसदम्मसारथी शरणं गच्छामि तं भगवन्तं अनुत्तरं पुरीसदम्मसारथी शरणं गच्छामि तं भगवन्तं अनुत्तरं पुरीसदम्मसारथी शिरसा नमामि सो भगवा इति सत्था देवमनुस्सानं वत सो भगवा तं भगवन्तं सत्था देवमनुस्सानं शरणं गच्छामि तं भगवन्तं सत्था देवमनुस्सानं शिरसा नमामि सो भगवा इति बुद्धो वत सो भगवा तं भगवन्तं बुद्धं शरणं गच्छामि तं भगवन्तं बुद्धं शिरसा नमामि सो भगवा इति भगवावत सो भगवा तं भगवन्तं शरणं गच्छामि तं भगवन्तं शिरसा नमामि
घनतम तम जालधंस वायो मुनिंदो अविगत वर्णानालोक हेतु हितस्स शिव पटेल बन्नंथं चापि दिब्बंखिनाणं दशबल मुनिनोहं दीप पूजं करोमि सुगंधिकाय वदनं अनंत गुणगंधिना सुगंधिनाहं गंधेन पूजयामि तथागतं अधिवासे तु नो भन्ते पाणियं उपनामितं अम्माकं अनुकंपाय महाकारुणिको जिनो अधिवासे तु नो भन्ते गिरानपच्चयं इमं अम्माकं अनुकंपाय महाकारुणिको जिनो वन्यगन्धगुणोपेतं एतं कुसुमसन्तति पूजयामि मुनिन्दस्स श्रीपादसरोरुहे पूजेमि बुद्धं कुसुमेन नेनं पुय्येन मेत्तेन लभामि मोक्षं पुप्पं मिलायति यथा इदं मे कायो तथा याति विनाशभावम् अम्माकं भगवतो एव कल्याण कीर्ति सदो अभुगतो योऽपि सो भगवा असितनुव्यञ्जनं प्रतिमण्डितं द्वन्ति साकार महापुरुषलक्षणं विचित्ररूपकायो सब्बाकार परिशुद्धशीलङ्घनाधन्ति परिशुद्धशीलखन्धान्ति गुणरत्नसमिद्धधम्मकायो यशमहन्तं पुण्यमहन्तं थाममहन्तं इन्द्रिमहन्तं पन्यामहन्तं पारगतो असमो असमसमो अपट्टिमो अपट्टिसमो अपट्टिभागो अपट्टिपुग्गलो अरहं सम्मा सम्बुद्धो विद्याचरणसम्पन्नो सुगतो लोकविदु अनुत्तरो पुरीसदम्म सारथी सत्था देवमनुस्सानं बुद्धो भगवाति बुद्धं जीवितपर्यन्तं यावन्निर्वाणं शरणं गच्छामि एच बुद्धातीताच एच बुद्धानागता पचुपन्नाच ये बुद्धा अहं वन्दामि सर्वदा नत्थि मे शरणं नय्यं बुद्धो मे शरणं वरम् एतेन सत्यवज्रेण होतु मे जयमङ्गलम् उत्तमङ्गेन वन्देऽहं पादपंसुवरूत्तमम् बुद्धो यो खलितो दोषो बुद्धो खमतु तं मम स्वाख्यातो भगवता धम्मो सन्दिट्ठिको अकालिको एहि पस्सिकोपनायिको पश्चत्तं वेदितव्यो विन्यूहीति धम्मं विवीतपर्यन्तं
यावणि बाणं शरणं गच्छामि एच धम्मातीताच एच धम्मानागता पचुपन्नाच ए धम्मा अहं वन्दामि सबदा नत्थि मे शरणं अय्यं धम्मो मे शरणं वरम् एतेन सत्यवज्रेण होतु मे जयमङ्गलम् उत्तमङ्गेन वन्देऽहं धम्मं द्विविधं वरम् धम्मे यो खलितो दोषो धम्मो खमतु तं मम सुपटिपन्नो भगवतो सावकसङ्गो उजिपटिपन्नो भगवतो सावकसङ्गो न्यायपटिपन्नो भगवतो सावकसङ्गो सामीचिपटिपन्नो भगवतो सावकसङ्गो यदिदं चत्तारि पुरिसयुगाणि अट्ठपुरिसपूगला यस्य भगवतो सावकसङ्गो आहुणय्यो पाहुणय्यो दक्षिणय्यो अंजलीकरणयो अनुत्तरं पुय्यं खेतं लोकसाति संगं जीवितपर्यन्तं यावन्निर्वाणं शरणं गच्छामि एच संगातीताच एच संगानागता पचुपन्नाच ए संगा अहं वन्दामि सबदा नत्थि मे शरणं अय्यं संगो मे शरणं वरम् एतेन सत्यवज्रेण होतु मे जयमङ्गलम् उत्तमङ्गेन वन्देऽहं संगं द्विविधोत्तमं संगे यो खलितो दोषो संगो खमतु तं मम बुद्धधम्माच पच्चेक बुद्धसंगाच सामिका दासो वहास्मि तेन सन् गुणठातु शिरे सदा तिसरणं तिलक्षणोपेक्षं निब्बाणं मन्तिमं सुखं सुवन्दे शिरिसा नित्यं लभामीति विधामहम् तिसरणच्च शिरे ठातु तिलक्षणम् उपेक्षाच शिरे ठातु निब्बाण ठातु मे शिरे बुद्धे सकरुण वन्दे धम्मे पच्चेक संबुद्धे संगे च शिरिसावेव तिगाणिच्चं नमामहम् नमामि सत्थूनुवादपमादवचनन्तीमं सब्बेऽपि चेति ये वन्दे उपजाचर्याममं मह्यं प्रणामतेजेन चित्तं पापे हि मुञ्चितं बुद्धधम्माच संगं सुगतं तनुभवा धातु गब्बे लंकाय जम्बुदीपेति दश पुरवरे नाग लोके चथूपे सब्बे बुद्धस्य बिम्बे सकल दश दिशे केसलोमादिधातु वन्दे सब्बेऽपि बुद्धं दशबलतनुजं बोधिचेत्यं नमामि।
वन्दामि चेतियं सब्बठाणे सुपतीठितं शारीरिकधातु महाबोधि बुद्धरूपं सकलं सदा यस्य मूले निसिन्नो संवारी विजयंका पत्तो सब्बणुतं सत्था वन्दे तं बोधिपादपम् इमे ते महाबोधि लोकनाथेन पूजिता अहं पीते नमस्सामि बोधिराजानमत्थुते पठमं बोधिपल्लङ्कं द्वितीयं संगरीमिंसं तृतीयं चक्रमणं श्रेष्ठं चतुर्थं रत्नाघरं पंचमं गजपालं च मुचलिन्देन षष्ठमं सप्तमं राजायतनं वन्दे तं मुनिसेवितं महादयो महासत्यो बोधिमूले निसीद्य पंचमारे परादे त्वां पत्तो सम्बोधिमुत्तमम् एतेन सच्चवज्रेण सोत्ति मे होतु सर्वदा चतुस्सुता महादाठा निब्बाण सुखदायका पूजिता नरदेवेहि तापि वन्दामि धात्यो इत्येवमंसन्तं नमस्सनीयं नमस्समानोरतनत्तयं पुण्याभिसन्दविपुलङ्गलन्थं तस्सानुभावेण हतन्तरायो पुण्याभिसन्दं विपुलङ्गलन्थं तस्सानुभावेण हतन्तरायो कायेन वाचा चित्तेन पमादेन मया कृतम् अच्चयं खममे भन्ते भूरिपय्यं तथागत कायेन वाचा चित्तेन पमादेन मया कृतम् अच्चयं खममे धम्मं सन्दिठिककालिक कायेन वाचा चित्तेन पमादेन मया कृतम् अच्चयं खममे सङ्गं सुपटिपन्नं अनूत्तरम् तनूरुवनटमगे सीत कयवचनतिदोषिणं वरदकसिदूणाणं समायदिमि बेतीयण इमिना वन्दनमान पूजापटिपत्यानुभावेन आसवखय्यावहं होतु सर्वदुःखा पमुञ्चतु भवतु सर्वमङ्गलं रक्षन्तु सर्वदेवता सर्वबुद्धानुभावेन सदा सोत्थि भवन्तु ते भवतु सर्वमङ्गलं रक्षन्तु सर्वदेवता सर्वधर्मानुभावेन सदा सोत्थि भवन्तु ते भवतु सर्वमङ्गलं रक्षन्तु सर्वदेवता
सब्बसङ्घानुभावेन सदा सोत्थी भवन्तु ते एतावता चाम्मेहि सम्भवन्तं पुण्यसम्पदन् सब्बे देवानुमोदन्तु सब्बसम्पत्तिसिद्धिया आकाशष्ठा च भूमष्ठा देवानागमहेन्दिका पुण्यन्तं अनुमोदित्वा चिरं रक्षन्तु लोकशासनम् इदं मे नातिनं होतु सुखिता होतु नातयो इमिना पुण्यकम्मेन उपछाया गुरुत्तरा आचार्य उपकाराच माता पिता पिया मम सूर्यो चंद्रिमा राजा गुणवंता नरापि च ब्रह्ममाराच इंदाच लोकपालाच देवता यमो मित्ता मनुष्याच मध्यन्ताच तवेरिणो सब्बे सत्था सुखी होन्तु पुण्यानि पकतानि मे सुखं सन्ति विधं देन्तु क्षिपं पापेयतो मतम् इमिना पुण्यकम्मेन इमिना उद्दिश्येण च क्षिपाहं सुलभे चैव तन्नुपादानसेदनम् ईसन्तानेहीना धम्मायाव निब्बाणतो मम न सन्तु सर्वदा एव यत्थं जातो भवे भवे उजीचितो सति पन्नो सल्लेखो वीर्यवामिना मारालभन्तु नोकांस कान्तु च वीरयेषु मे बुद्धादीपवरो नाथो धम्मो नाथो वरुत्तमो नाथोपच्चेक सम्बुद्धो संगो नाथोत्तरो मम तेषु तम्मानुभावेन मारोङ्कासु लभन्तु मा सब्बेषु दीपनगरेषु चक्रवाले देवासुरा गरुडरक्षसु नागयक्षा रक्षन्तु मन्व्रतनुभावबलेन नित्यं भवगुपादाय वेच्चुहेष्ठतो एतन्तरे सत्तकायुपपन्ना रूपी अरूपी च सन्नसन्निनो दुःखापमञ्चतु फुसन्तु निबुन्ति देवो असत्तु कालेन सस्य सम्पत्ति होतु च पीतो भवतु लोको च राजा भवतु धम्मिको नखत्तयखभूतानं पापगहानिवारण परितस्सानुभावेन हन्तु ते समुपद्रवे इमिना पुण्यकम्मेन मामे बालसमागमो सन्तसमागमो होतु यावनिर्वाणपत्या पटिसंविद्धा मोक्षो च या च सावकपारमी पच्चेकबोधि बुद्धभूमि सब्बमेते समिञ्जतु इमिना पुण्यकम्मेन उपजाया गुणोत्तरा आचार्योपकाराच माता पिता पिया मम
सूर्यो चंदिमा राजा गुणवंता नरापीच ब्रह्ममाराच इंदाच लोकपालाच देवता यमोमित्ता मनुष्याच मध्यंता वेरिकापीच सब्बे सत्ता सुखी होंतु पुण्यानी पकताणी मे सुखं संति विधं दैतु किप्प पापे यथो मतं इमिना पुण्यकम्मेन इमिना उद्दिसेन च किप्पाहं सुलभे चैव तन्नुपादान सेदनं एसंताने हिना धम्मा यावनिर्वाणतो मम न सन्तु सर्वदाएव यथ जातो भवे भवे उजीचितो सती पन्नो सल्लेखो वीर्यवाविना मारालमन्तु नौकासं कान्तुंस वीर्येषु मे बुद्धादीपवरो नाथो धम्मो नाथो वरुत्तमो नाथोपच्चैक संबुद्धो संगो नाथोत्तरो मम तेषोत्तमानुभावेन मारोकासं लभन्तु देवो वसतु कालेन सस्य सम्पत्ति होतु च पीतो भवतु लोको च राजा भवतु धम्मिको भवगुपादाय विचिहेष्टतो एतन्तरे सत्कायुपपन्ना रूपी अरूपी च सन्निसन्निनो दुःखापमञ्चतु पुස්සतु निबुन्ति सब्बे सत्ता सुखी होन्तु सब्बे होतु च खेमिनो सब्बे भद्राणि पश्यन्तु मा कञ्चि दुःखमागमा इमिना पुण्यकम्मेन मामे बालसमागमो सन्तसमागमो होतु यावनिर्वाणपत्तिया ये संता संत चित्ताति शरण शरणायथं लोकंतरे वा भुम्मा भुम्मा च देवा गुणगहन व्यावटा सब्बकालं एते आयन्तु देवावर कनकमये मेरुराजेव सन्तो संतो सहेतु मुनिवर वचनं सोतुमग्गं समग्गं सब्बेषु चक्रवालेषु एखा देवाच ब्रह्मणो यं अम्मेहि कन्तं पुण्यं सब्बसम्पत्ति साधकं सब्बे ते अनुमोदित्वा समग्गा शासने रता पमादरहिता होन्तु आरक्षांसु विशेषतो शासनस्तस्य लोकस्य उद्दीभवतु सर्वदा शासनमपि च लोकं च देवा रक्षन्तु सर्वदा सन्धि होतु सुखी सब्बे परिवारे हि अत्तनो अनिदा सुमना होन्तु नातिभिः राजतो वा चोरतो वा मनुष्यतो वा अमनुष्यतो वा अज्ञितो वा उदकतो वा पिशाचतो वा खानुकतो वा कंटकतो वा नखत्तो वा जनपद रोगतो वा सधम्मतो वा असंधितो वा असपुरी सतो वा चंडहत्ति अस्समीग
गोन कुकुर विविच्चिक मनी सप्पदीपी अच्छ तरस सुकरमैस यक्ष रक्षसादीहि नाना भयतो वा नाना रोगतो वा नाना उपद्रतो वा आरक्ष गहन्तु संसारे संतरन्तानं सब दुःख विनाशके सत्तदम्मे च बोधंगे मारसेनापमदिनो बुज्जित्वा एपि मे सत्ताति भवामुताभ्युत्तमम् अजाति अवरं व्याधि अमतं निभयं गता एवमादि गुणोपेतं अनेक गुणसंगहम् ओसगं इमं मन्तं बोझंगं तं वनामये बोझंगो सती संगातो धम्माणं विचयो तथा वीर्यं पिति पस्सन्धि बोझंगाच ततो परे समादुपेक्षा बोझंगा सत्ते मे सबदर्शिना मुनिना सम्मद्दखाता भाविता बहुलीकता सवन्तन्ति अभिन्नाय निब्बाणाय च बोधिया एतेन सच्च वज्रेण सोति मे होतु सबदा एकस्मिन् समये नाथो मोग्गलानञ्च कश्यपन् गिलाने दुःखिते दिस्वा बोझंगे सत्तदेशै ते चङ्तङ्गभिनन्दित्वा रोगामुच्चिन् सूतं खणे एतेन सच्च वज्रेण सोत्थि मे होतु सबदा एकदा धम्मराजापि गेलन्निनाभिपीलितो चुन्दथैरेण तवैव भनापेत्वान् सादरम् सम्मुदिष्ठा च आबादा तम्मा उट्ठासि ठाणसो एतेन सच्च वज्रेण सोति मे होतु सबदा पहिना तेच आबादातिन्न नम्पी महेशिनं मग्गाहत किलेशाच पत्तानुपत्तिधम्मतं एतेन सच्च वज्रेण सोत्ति मे होतु सबदा अत्तुपमाय सब्बं संसत्तानं सुखकामतं पश्यित्वा कमतो मेत्तं सब्बसत्तेषु भावये सुखी भवयं निदुःखो अहं नित्यं अहं वियं हिता च मे सुखी होन्तु मज्जथाथ च वेरिणो इम्हंगी गोमखे तम्मी सत्ता होतु सुखी सदा ततो परंच राज्येषु चक्रवालेषु जन्तुनो समन्ता चक्रवालेषु सत्तानन्तेषु पाणिनो सुखिनो पुग्गला भूता अत्तभावगता सिंयो तथा इत्थि पुमातेव नरियापि च देवानरापायठा तथा दशसि सातु चाति भावेत्वा चतुरारक्षा आवज्जय्यनन्तरं महासवेगवत्थूनि अट्ठट्ठितं वीर्यो जाति जरा व्याधि च्युति अपाया अतितपत्तकवट्ट दुःखम् इदानी आहार गवेट्ठी दुःखं
संवेग थुनी माणी ठं पातोच सायमपि चेव इमं विधिन्यो आसेवतो सततमत्तं हिताभिलाषी पप्पोति सोति पुलंहत पारिपथो सेठं सुखं मुनिविशिष्टमतं सुखेन चाति आयुवड्डको धनवड्डको सिरिवड्डको यशवड्डको बलवड्डको वन्नवड्डको सुखवड्डको होतु सबदा दुःख रोग भयावेरा शोका सब्बे उपद्रवा अनेकान्तरायापि विसस्सतुं तेजसा जय सिद्धि धनं लाभं सोत्ति भागं सुखं बलं सिरियायुच वन्नोच भोगावुद्धीच यशवा यतवस्साच आयुच जीवा सिद्धि भवन्